आषाढी दुर्गाष्टक स्तोत्र कात्यायनी महामाये वान धनुर्धरे खड्गधारिणी चण्डी देवी नमोस्तुते वसुदेवसुते काली वासुदेवसहोदरी वसुन्धराश्रिये नन्दे दुर्गादेवी नमोस्तुते योगनेत्रे महानेत्रे योगमाये महेश्वरी योगसिद्धिकरीषु दुर्गादेवी नमोस्तुते शङ्खचक्रगदापाणे शर्गजायतबाहवे पीताम्बरधरे धन्ये दुर्गा दुर्गादेवी नमोस्तुते रुग्यजुस्सामतर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गा दुर्गादेवी नमोस्तुते ऋष्णिनां कुलसम्भुते विष्णुनाथसहोदरी ऋष्णिरूपधरे धन्ये देवी नमस्तु ते सर्वज्ञे सर्वे सर्वेशे भारे, दुर्गा सर्वामृतजटाभारे दुर्गादेवी अष्टबाहु महासत्वे अष्टमी नवमी प्रिये अष्टहासप्रिये भद्रे दुर्गादेवी नमस्तुते दुर्गाष्टकमिदं पुण्यं भक्तित्वया पठेन सर्वकामं वाप्नोति दुर्गालोकं गङ्गं स गच्छति